श्री उमा महेश्वरी स्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टिवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां वीरेञ्च विष्णवेन्द्रसुपूजिताभ्यां विभूतिपाटेरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्यां अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कंकालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसम्भृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जटिलन्धरभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनोजोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां विषमीक्षणाभ्यां बिल्वच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। श्रीमहामृत्युञ्जय कवचम्। श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वरवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत् तथैव सर्वदिक्पाला अमरत्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दो अनुष्टुवृदाहृदान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे
विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादुरयुग्मं मे पातु वामाङ्गशासनः मृत्युर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताशपदद्वन्द्वं पातु सर्वेश्वरोहरः प्रसौ मे श्रीशिवः पातु नीलकण्ठस्य पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वपद्विनिवारणः वारुण्या अर्धम्नारेषु वायव्यं पातु शङ्करः कपर्दे पातु कौवर्या मेषान्यामीश्वरोऽवतु ईशानः सलिलीपायात् घोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यम् आयुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भोजपत्रे तु यैदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारिभयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्रीचन्द्रकवचस्तोत्रम् ॐ अस्य श्री चन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधु सदा सर्वाण्यानानि चाङ्गानि पातु चन्दुखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्री उमा महेश्वरी स्तोत्रम्
नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टिवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां वीरेञ्च विष्णवेन्द्रसुपूजिताभ्यां विभूतिपाटेरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यामतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यामशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसम्भृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जटिलन्धरभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनोजोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां विषमीक्षणाभ्यां बिल्वच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। श्रीमहामृत्युञ्जय कवचम् श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत् तथैव सर्वदिक्पाला अमरत्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुवृदाहृदान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु
ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादुरयुग्मं मे पातु वामाङ्गशासनः मृत्युर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताश्च पदद्वन्द्वं पातु सर्वेश्वरोहरः प्रसौ मे श्रीशिवः पातु नीलकण्ठस्य पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वपद्विनिवारणः वारुण्यार्धनारेषु वायव्यं पातु शङ्करः कपर्दे पातु कौवर्या मेषान्यामीश्वरोऽवतु ईशानः सलिले पायात् घोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यम् आयुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भोजपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारिभयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्रीचन्द्रकवचस्तोत्रम् ॐ अस्य श्री चन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधु सदा सर्वाण्यानानि चाङ्गानि पातु चन्दुखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्री उमा महेश्वरी स्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां
परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टिवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां वीरेञ्च विष्णवेन्द्रसुपूजिताभ्यां विभूतिपाटेरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसम्भृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जटिलन्धरभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनोजोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां विषमीक्षणाभ्यां बिल्वच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। श्रीमहामृत्युञ्जय कवचम् श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत् तथैव सर्वदिक्पाला अमरत्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुवृदाहृदान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे
सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः वन्दनादूरयुग्मं मे पातु वामाङ्गशासनः मृत्युर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताश्च पदद्वन्द्वं पातु सर्वेश्वरोहरः प्रसौ मे श्रीशिवः पातु नीलकण्ठस्य पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वपद्विनिवारणः वारुण्यार्धम्नारेषु वायव्यं पातु शङ्करः कपर्दे पातु कौवेर्या मेषान्यामीशरुवतु ईशानः सलिले पायात् घोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यं कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यम् आयुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भोजपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारिभयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्रीचन्द्रकवचस्तोत्रम् ॐ अस्य श्री चन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधु सदा सर्वाण्यानानि चाङ्गानि पातु चन्दुखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्री उमा महेश्वरी स्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां
नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टिवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां विरिञ्च विष्णवेन्द्रसुपूजिताभ्यां विभूतिपाटेरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसम्भृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जटिलन्धरभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनोजोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां विषमीक्षणाभ्यां बिल्वच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। श्रीमहामृत्युञ्जय कवचम् श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत् तथैव सर्वदिक्पाला अमरत्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुभृदाहृदान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं
नाभिमुर्वारुकमिव पातु मां पार्वती पतिः वन्दनादुरयुग्मं मे पातु वामाङ्गशासनः मृत्युर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताश्च पदद्वन्द्वं पातु सर्वेश्वरो हरः प्रसौ मे श्रीशिवः पातु नीलकण्ठस्य पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वपद्विनिवारणः वारुण्यार्धनारेषु वायव्यं पातु शङ्करः कपर्दे पातु कौवेर्या मेषान्यामीशरुवतु ईशानः सलिले पायात् घोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यां कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यम् आयुरारोग्यदायकं त्रिसन्ध्यां यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भोजपत्रे तु यैदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारिभयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरे न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्रीचन्द्रकवचस्तोत्रम् ॐ अस्य श्री चन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधु सदा सर्वाण्यानानि चाङ्गानि पातु चन्दुखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्री उमा महेश्वरी स्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां
नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टिवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां वीरेञ्च विष्णवेन्द्रसुपूजिताभ्यां विभूतिपाटेरविलेपनाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिवन्दिताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पंचाक्षरी पाञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहिताङ्कराभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कंकालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्याम् अशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसम्भृताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां जटिलन्धरभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनोजोद्भवपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां विषमीक्षणाभ्यां बिल्वच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शंकर पार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शंकर पार्वतीभ्यां स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। श्रीमहामृत्युञ्जय कवचम् श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत तथैव सर्वदिक्पाला अमरत्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दो अनुष्टुवृदाहृदान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव
पातु मां पार्वतीपतिः। वन्दना दूरयुग्मं मे पातु वामाङ्गशासनः। मृत्युर्जानुयुगं पातु दक्षयज्ञविनाशनः। जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः। मामृताश्च पदद्वन्द्वं पातु सर्वेश्वरोहरः। प्रसौ मे श्रीशिवः पातु नीलकण्ठस्य पार्श्वयोः। ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः। अधः पातु सदा शम्भुः सर्वपद्विनिवारणः। वारुण्यार्धनारेषु वायव्यं पातु शङ्करः। कपर्दे पातु कौवर्या मेषान्यामीशरुवतु। ईशानः सलिले पायात् घोरः पातु कानने। अन्तरिक्षे वामदेवः पायात् तत्पुरुषो भुवि। श्रीकण्ठः शयने पातु भोजने नीललोहितः। गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः। सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु। इति ते कथितं दिव्यं कवचं सर्वकामदं। सर्वरक्षाकरं सर्वग्रहपीडानिवारणं। दुःस्वप्ननाशनं पुण्यम् आयुरारोग्यदायकम्। त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते। लिखितं भोजपत्रे तु यैदं मे व्यधारयेत्। तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः। डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः। बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात्। उपग्रहाश्चैव मारिभयं चौराभिचारिणः। इदं कवचमायुष्यं कथितं तव सुन्दरी। न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन। श्रीचन्द्रकवचस्तोत्रम्। ॐ अस्य श्री चन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः। श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं। वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं। शशि पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः। प्राणं सपाकरः पातु मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा। करो सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः। उरुतारापतिः पातु मृगाङ्को जानुनी सदा। अब्धिजः पातु मे जङ्घे पातु पादौ विधु सदा। सर्वाण्यानानि चाङ्गानि पातु चन्दुखिलं वपुः। एतद्धि कवचं दिव्यं भुक्ति मुक्तिप्रदायकम्। यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्री उमा महेश्वरी स्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां
नमः शिवाभ्यां सरसोत्सवाभ्यां नमस्कृताभीष्टिवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां वीरेञ्च विष्णवेन्द्रसुपूजिताभ्यां विभूतिपाटेरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अतिसुन्दराभ्याम् अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहिताङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्याम् अशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसम्भृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जटिलन्धरभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनोजोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां विषमीक्षणाभ्यां बिल्वच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठे द्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। श्रीमहामृत्युञ्जय कवचम् श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वरवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत् तथैव सर्वदिक्पाला अमरत्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दो अनुष्टुवृदाहृदान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः। वन्दनादुरयुग्मं मे
पातु वामाङ्गशासनः मृत्युर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताश्च पदद्वन्द्वं पातु सर्वेश्वरोहरः प्रसौ मे श्रीशिवः पातु नीलकण्ठस्य पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वपद्विनिवारणः वारुण्या अर्धम्नारेषु वायव्यं पातु शङ्करः कपर्दे पातु कौवर्या मेषान्यामीश्वरोऽवतु ईशानः सलिले पायात् घोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यां कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यम् आयुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भोजपत्रे तु यैदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ते तस्य दर्शनात् उपग्रहाश्चैव मारिभयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरे न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्रीचन्द्रकवचस्तोत्रम् ॐ अस्य श्री चन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधु सदा सर्वाण्यानानि चाङ्गानि पातु चन्दुखिलं वपुः एतद्धि कवचं दिव्यां भुक्ति मुक्ति प्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्। श्री उमा महेश्वरी स्तोत्रम्। नमः शिवाभ्यां नवयौवनाभ्यां परस्पराश्लिष्टवपुर्धराभ्यां नगेन्द्रकन्या वृषकेतनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां सरसोत्सवाभ्यां
नमस्कृताभीष्टवरप्रदाभ्यां नारायणेनार्चितपादुकाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां वृषवाहनाभ्यां वीरेञ्च विष्णवेन्द्रसुपूजिताभ्यां विभूतिपाटेरविलेपनाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जगदीश्वराभ्यां जगत्पतिभ्यां जयविग्रहाभ्यां जम्भारिमुखैरभिवन्दिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां परमौषधाभ्यां पञ्चाक्षरी पञ्जररञ्जिताभ्यां प्रपञ्चसृष्टिस्थितिसंहृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यामतिसुन्दराभ्यां अत्यन्तमासक्तहृदम्बुजाभ्याम् अशेषलोकैकहितङ्कराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां कलिनाशनाभ्यां कङ्कालकल्याणवपुर्धराभ्यां कैलासशैलस्थितदेवताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यामशुभापहाभ्याम् अशेषलोकैकविशेषिताभ्याम् अकुण्ठिताभ्यां स्मृतिसम्भृताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां रथवाहनाभ्यां रवीन्दुवैश्वानरलोचनाभ्यां राकाशशाङ्काभमुखाम्बुजाभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां जटिलन्धरभ्यां जरामृतिभ्यां च विवर्जिताभ्यां जनार्दनोजोद्भवपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां विषमीक्षणाभ्यां बिल्वच्छदामल्लिकदामवृद्भ्यां शोभावती शान्तवतीश्वराभ्यां नमो नमः शङ्करपार्वतीभ्यां नमः शिवाभ्यां पशुपालकाभ्यां जगत्त्रयीरक्षणबद्धहृद्भ्यां समस्तदेवासुरपूजिताभ्यां नमो नमः शङ्करपार्वतीभ्यां स्तोत्रं त्रिसन्ध्यां शिवपार्वतीभ्यां भक्त्या पठेद्वादशकं नरो यः स सर्वसौभाग्यफलानि भुङ्क्ते शतायुरान्ते शिवलोकमेति। श्रीमहामृत्युञ्जय कवचम् श्रीदेव्युवाच भगवन् सर्वधर्मज्ञ सृष्टिस्थितिलयात्मक मृत्युञ्जयस्य देवस्य कवचं मे प्रकाशय। श्री ईश्वर उवाच शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदं मार्कण्डेयोऽपि यद्धृत्वा चिरञ्जीवी व्यजायत् तथैव सर्वदिक्पाला अमरत्वमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुवृदाहृदान् मृत्युञ्जयः समुद्दिष्टो देवता पार्वतीपतिः देहारोग्यदलायुष्ट्वे विनियोगः प्रकीर्तितः। ॐ त्र्यम्बकं मे शिरः पातु ललाटं मे यजामहे सुगन्धिं पातु हृदयं जठरं पुष्टिवर्धनं नाभिमुर्वारुकमिव पातु मां पार्वतीपतिः। वन्दनादुरयुग्मं मे पातु वामाङ्गशासनः
मृत्युर्जानुयुगं पातु दक्षयज्ञविनाशनः जङ्घायुग्मं च मुक्षीय पातु मां चन्द्रशेखरः मामृताश्च पदद्वन्द्वं पातु सर्वेश्वरोहरः प्रसौ मे श्रीशिवः पातु नीलकण्ठस्य पार्श्वयोः ऊर्ध्वमेव सदा पातु सोमसूर्याग्निलोचनः अधः पातु सदा शम्भुः सर्वपद्विनिवारणः वारुण्यार्धनारेषु वायव्यं पातु शङ्करः कपर्दे पातु कौवर्या मेषान्यामीश्वरोऽवतु ईशानः सलिले पायात् घोरः पातु कानने अन्तरिक्षे वामदेवः पायात् तत्पुरुषो भुवि श्रीकण्ठः शयने पातु भोजने नीललोहितः गमने त्र्यम्बकः पातु सर्वकार्येषु भूपतिः सर्वत्र सर्वदेहं मे सदा मृत्युञ्जयोऽवतु इति ते कथितं दिव्यां कवचं सर्वकामदं सर्वरक्षाकरं सर्वग्रहपीडानिवारणं दुःस्वप्ननाशनं पुण्यम् आयुरारोग्यदायकं त्रिसन्ध्यं यः पठेदेतान् मृत्युस्तस्य न विद्यते लिखितं भोजपत्रे तु य इदं मे व्यधारयेत् तं दृष्ट्वैव पलायन्ते भूतप्रेतपिशाचकाः डाकिन्यश्चैव योगिन्यः सिद्धगन्धर्वराक्षसाः बालग्रहादिदोषा हि नश्यन्ति तस्य दर्शनात् उपग्रहाश्चैव मारिभयं चौराभिचारिणः इदं कवचमायुष्यं कथितं तव सुन्दरी न दातव्यं प्रयत्नेन न प्रकाश्यं कदाचन श्रीचन्द्रकवचस्तोत्रम् ॐ अस्य श्री चन्द्रकवचस्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमा पातु श्रुति पातु निशापतिः प्राणं सपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करो सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः उरुतारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधु सदा सर्वाण्यानानि चाङ्गानि पातु चन्दुखिलं वपुः एतद्धि कवचं दिव्यं भुक्ति मुक्तिप्रदायकं यः पठे शृणुयाद्वापि सर्वत्र विजयी भवेत्।